श्री गुरुभ्यो नमः। नमः सर्वेभ्यः। मम नाम सुखदेव साहू। अहमत्र भारतीयज्ञानपरम्परायाः अङ्गत्वेन पाणिनीयव्याकरणे अतिप्रसिद्धान् प्रादीन् आदाय समासेन किञ्चित् आलोचयामि। पाणिनीयव्याकरणे प्रादीनां संज्ञाचतुष्टयं विहितमस्ति। प्रादयः निपातसंज्ञकाः, उपसर्गसंज्ञकाः, गतिसंज्ञकाः, कर्मप्रवचनीयसंज्ञकाश्च भवन्ति। परन्तु अत्र वयं प्रादीनां निपातसंज्ञा, उपसर्गसंज्ञा, गतिसंज्ञा इति संज्ञात्रयम् आदाय आलोचयामः। तत्र आदौ प्रादीनां निपातसंज्ञा विषये उच्यते। प्रादीनां निपातसंज्ञा विधायकं सूत्रमस्ति प्रादयः इति। सूत्रे अस्मिन् एकमेव पदमस्ति प्रादयः इति। तच्च प्रथमा बहुवचनान्तम् अस्ति। अस्मिन् सूत्रे प्रागीश्वरान् निपाताः इति अधिकारसूत्रात् निपाताः इति प्रथमा बहुवचनान्तस्य पदस्य अधिकारः आगच्छति। पुनः चादयो सत्त्वे इत्यस्मात् सूत्रात् असत्त्वे इति सप्तम्यन्तस्य पदस्य अनुवृत्तिः भवति। अत्र असत्त्वे इति पदस्य कः अर्थः इति इत्यत्र जिज्ञासा भवति। तत्र उच्यते न सत्त्वम् इति असत्त्वम्। सत्त्वं नाम द्रव्यं, द्रव्यं च लिङ्गसंख्या अन्वयी भवति। अर्थात् यस्मिन् लिङ्गस्य संख्यायाः वा अन्वयः भवति तद् द्रव्यम् इत्युच्यते। यथा घटः, पटः इत्यादयः। अत्र घटः इत्यत्र घटपदवाच्यः यः घटरूपः अर्थः वर्तते तस्मिन् अर्थे लिङ्गस्य संख्यायाः वा अन्वयः सम्भवति। अतः घटपदवाच्यः घटरूपः अर्थः द्रव्यमस्ति। न सत्त्वम् असत्त्वम् अर्थात् अद्रव्यम्, अर्थात् यस्मिन् लिङ्गस्य संख्यायाः वा अन्वयः न सम्भवति तत् अद्रव्यम् इत्युच्यते। यथा च इति शब्दः अस्ति। च इति शब्दस्य अर्थः अस्ति समुच्चयः। तर्हि च पदवाच्यः यः समुच्चयरूपः अर्थः अस्ति तस्मिन् लिङ्गस्य संख्यायाः वा अन्वयः न सम्भवति। अतः च पदवाच्यः समुच्चयरूपः अर्थः अद्रव्यम् अस्ति। एवञ्च असत्त्वमित्यस्य अद्रव्यम् इत्यर्थः अथवा द्रव्यभिन्नम् इति फलितार्थः। तर्हि अद्रव्य इत्यस्य असत्त्वे इत्यस्य अर्थः अद्रव्ये विद्यमानम् इति अर्थः। एवञ्च प्रादयः इति सूत्रस्य अर्थः भवति अद्रव्ये अर्थे विद्यमानाः ये प्रादयः ते निपातसंज्ञकाः भवन्ति इति। सूत्रे अस्मिन् प्रादयः इति पदम् अस्ति। अस्य पदस्य कः अर्थः? तर्हि प्र आदिर येषां ते प्रादयः। प्रादिः इति कश्चित् गणः अस्ति। अस्मिन् गणे तावत् 22 शब्दाः पठिताः सन्ति। तेषु आदिमः शब्दः अस्ति प्र इति। अतः अस्य गणस्य प्रादि इति नाम। तत्र प्रादिगणे के शब्दाः सन्ति? तर्हि प्र, पर, अप, सम, अनु, अब, निस्, निर्, दुस्, दुर्, बि, आङ्, नि, अधि, अपि, अति, सु, उत, अभि, प्रति, परि, उप इति एवं 22 प्रादयः विद्यन्ते। एते प्रादयः यदा अद्रव्यार्थवाचकाः भवन्ति तदा एतेषां निपातसंज्ञा भवति। इदानीं निपातसंज्ञायाः किं फलं? तर्हि उच्यते निपातसंज्ञायाः फलमस्ति स्वरादिनिपातम् अव्ययम् इत्यनेन निपातसंज्ञकानाम् अव्ययसंज्ञा भवति। ततः अव्ययादाप्सुपः इत्यनेन विभक्तेः लुक् भवति इति अस्य फलमस्ति। एवम् अन्यानि फलानि अपि सन्ति। इदानीम् उपसर्गसंज्ञायाः विषये आलोच्यते। प्रादीनाम् उपसर्गसंज्ञा विधायकं सूत्रमस्ति उपसर्गाः क्रियायोगे। सूत्रे अस्मिन् पदद्वयं विद्यते। उपसर्गाः इति प्रथमा बहुवचनान्तं पदं, क्रियायोगे इति सप्तमी एकवचनान्तं पदम्। अस्मिन् सूत्रे प्रागीश्वरान् निपाताः इत्यस्मात् सूत्रात् प्राक् इति अव्ययपदं, निपाताः इति प्रथमा बहुवचनान्तं पदं च अधिक्रियेते। पुनः अस्मिन् सूत्रे
प्रादयः इत्यस्मात् सूत्रात् प्रादयः इति पदमपि आगच्छति। तेन अस्य सूत्रस्य अर्थः भवति क्रियायोगे प्रादयः प्राक् निपातसंज्ञकाः भवन्ति, ततः उपसर्गसंज्ञकाः भवन्ति। अर्थात् प्रादीनाम् आदौ निपातसंज्ञा विधीयते, तदनन्तरम् उपसर्गसंज्ञायाः विधानं क्रियते। अत्र क्रियायोगे इत्यस्य क्रियायुक्ताः इत्यर्थः। एवञ्च क्रियायुक्ताः प्रादयः प्राक् निपातसंज्ञकाः सन्तः उपसर्गसंज्ञकाः भवन्ति इति अस्य सूत्रस्य अर्थः। अत्र एका जिज्ञासा भवति, ननु प्रादयः इति सूत्रेण पूर्वं निपातसंज्ञायाः विधानं कृतमस्ति, उपसर्गाः क्रियायोगे इति सूत्रेण पुनः निपातसंज्ञायाः उपसर्गसंज्ञायाश्च विधानं क्रियते। अत्र पूर्वतः सिद्धायाः निपातसंज्ञायाः उपसर्गाः क्रियायोगे इत्यनेन सूत्रेण पुनः विधानं किमर्थम्? अर्थात् अस्य इदं तात्पर्यमस्ति यत् उपसर्गाः क्रियायोगे इत्यनेन सूत्रेण केवलम् उपसर्गसंज्ञायाः एव विधानं भवतु, पूर्वतः तु निपातसंज्ञायाः विधानं सिद्धमेव अस्ति। तर्हि तत्र समाधानत्वेन उच्यते, यदि उपसर्गाः क्रियायोगे इत्यस्मिन् सूत्रे संज्ञाद्वयं न कुर्मः तदा किं भवति? निपातसंज्ञा उपसर्गसंज्ञा इत्यनयोः संज्ञायोः समुच्चयः न भविष्यति, समुच्चयः न प्राप्यते। अस्य किं तात्पर्यं? तर्हि एकं सूत्रमस्ति आकडाराद् एका संज्ञा, इदम् अधिकारसूत्रमस्ति। अस्य सूत्रस्य अधिकारे ये शब्दाः पठिताः सन्ति कियत्पर्यन्तं? कडाराः कर्मधारय इति सूत्रात् प्राक्। अनेन सूत्रेण इदमुच्यते, कडाराः कर्मधारय इति सूत्रात् प्राक् याः संज्ञाः भवन्ति ताः समुचिताः न भवन्ति। अर्थात् एकस्य एका एव संज्ञा भवति। यथा प्रकृतस्थले वयं चिन्तयामः, प्रादयः इत्यस्य प्रादयः इति सूत्रेण प्रादीनां निपातसंज्ञा भवति, उपसर्गाः क्रियायोगे इति सूत्रेण प्रादीनां केवलं यदि उपसर्गसंज्ञायाः एव विधानं क्रियते, तर्हि एतत् सूत्रद्वयमपि कडाराः कर्मधारये इत्यस्य अधिकारे पठितः अस्ति, सूत्रद्वयं पठितमस्ति। तस्मात् यदा प्रादीनां निपातसंज्ञा भवति तदा तेषाम् उपसर्गसंज्ञा नास्ति, यदा तेषाम् उपसर्गसंज्ञा भवति तदा तेषां निपातसंज्ञा नास्ति। यतोहि आकडाराद् एका संज्ञा इत्यत्र इदमेव उक्तमस्ति यत् द्वयोः संज्ञयोः समुच्चयः न भवति। तस्मात् द्वयोः संज्ञयोः समावेशः अथवा समुच्चयः न कदापि सम्भवति। एतदर्थं किं कृतम्? उपसर्गाः क्रियायोगे इति सूत्रे निपातसंज्ञायाः उपसर्गसंज्ञायाः इति द्वयोः संज्ञयोः समावेशः कृतः। तत् कथं भवति? तर्हि उच्यते, उपसर्गाः क्रियायोगे इति सूत्रेण आदौ निपातसंज्ञा क्रियते। प्रादीनाम् आदौ निपातसंज्ञा भवति क्रियायोगे, तदनन्तरं निपातयुक्तानां तेषां प्रादीनां पुनः उपसर्गसंज्ञा क्रियते। तर्हि उपसर्गसंज्ञां प्रति निपातसंज्ञा कारणमस्ति। एवञ्च अनयोः निपातसंज्ञा उपसर्गसंज्ञयोः उपजीव्य-उपजीवकभावः वर्तते। एवम् उपजीव्य-उपजीवकभावः यदा भवति तदा संज्ञयोः मध्ये विरोधः न भवति, विरोधः न तिष्ठति। तस्मात् एकदा एव उभयोः संज्ञयोः प्राप्तिर्भविष्यति। एवञ्च द्वयोः संज्ञयोः समुच्चयः अथवा समावेशः लभ्यते। अस्य किं फलमस्ति? तर्हि उच्यते, एकम् उदाहरणमस्ति, प्रार्च्छति इति। प्रारिच्छति, उपरिच्छति इत्यादिषु प्र उप इति अनयोः रिच्छति इति क्रियया सह योगः अस्ति। अतः प्र इत्यस्य निपातसंज्ञा उपसर्गसंज्ञा इति उभयं सिद्ध्यति, उप इत्यस्यापि निपातसंज्ञा उपसर्गसंज्ञा इति उभयं सिद्ध्यति। अत्र निपातसंज्ञायाः फलमस्ति पूर्ववत् स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञायाः सिद्धिः, तदनन्तरम् अव्ययात् आप् सुपः इत्यनेन सुपः लुक् इति एतदपि। अत्र उपसर्गसंज्ञायाः फलमस्ति प्र इत्यस्य रेफोत्तरवर्ती यः अकारः वर्तते तेन सह रिच्छति इत्यस्य ऋकारस्य यदा नाम सम्बन्धः अन्वयः भवति तत्र वृद्धिः भवति। उपसर्गात् ऋति धातु इत्यनेन तत्र वृद्धिः भवति। यदि अत्र उपसर्गसंज्ञा न स्यात् तर्हि उपसर्गात् ऋति धातु इत्यस्य अत्र प्रवृत्तिः न स्यात्, तदा अत्र वृद्धिः न स्यात्।
अतः वृद्धि प्रार्चति उपार्चति इत्यादिषु वृद्धिः एव अस्य फलमस्ति। एतदनन्तरं गतिसंज्ञायाः विषये आलोच्यते। गतिसंज्ञाविधायकं सूत्रमस्ति गतिश्च इति। सूत्रे अस्मिन् पदद्वयं वर्तते। गतिः इति प्रथमा एकवचनान्तं पदं, च इति अव्ययपदम्। अस्मिन् सूत्रे अपि प्रागीश्वरान् निपाताः इत्यस्मात् प्राक् निपाताः इति पदद्वयम् अधिक्रियते। पुनः उपसर्गाः क्रियायोगे निपाताः इति सूत्रयोः अत्र अनुवृत्तिः भवति। एवञ्च अस्य सूत्रस्य अर्थः क्रियायोगे प्रादयः प्राक् निपातसंज्ञकाः भवन्ति, ततः गतिसंज्ञकाः भवन्ति। गतिश्च इति सूत्रे चकारः वर्तते, तेन चकारेण उपसर्गसंज्ञायाः अपि समुच्चयः भवति। एवञ्च प्रादयः प्राक् क्रियायोगे प्रादयः निपातसंज्ञकाः सन्तः उपसर्गसंज्ञकाः गतिसंज्ञकाश्च भवन्ति इति अर्थः आगच्छति। अत्र उदाहरणमस्ति प्रतिप्रणीतम् इति। प्रतिप्रणीतम् इति रूपे प्र इति प्र इत्यनेन सह नीतम् इति क्रियायाः योगः अस्ति। तर्हि प्रतिप्रणीतम् इत्यत्र प्र निपातसंज्ञा अस्ति गतिश्च इति सूत्रेण, पुनः गतिसंज्ञा अपि भवति, अस्य उपसर्गसंज्ञा अपि अस्ति। अत्र निपातसंज्ञायाः फलमस्ति अव्ययादाप्सुपः इत्यनेन सुपः लुक्, नाम अव्ययसंज्ञा आदौ तदनन्तरं सुपः लुक्। अत्र गतिसंज्ञायाः फलमस्ति गतिरनन्तरः इति सूत्रेण प्रकृतस्वरः अर्थात् उदात्तस्वरः प्र इत्यस्य सिद्ध्यति गतिरनन्तरः इति सूत्रेण। पुनः उपसर्गसंज्ञायाः फलमस्ति प्रतिप्रणीतम् इत्यत्र यः नकारः वर्तते तस्य उपसर्गादसमासेऽपि णोपदेशस्य इति सूत्रेण णत्वं भवति। तेन प्रतिप्रणीतम् इति इष्टस्य रूपस्य सिद्धिः अस्ति। अत्र अन्या एका जिज्ञासा अस्ति, ननु प्रादयः उपसर्गाः क्रियायोगे इति सूत्रद्वयं वर्तते। उपसर्गाः क्रियायोगे इत्यस्मिन् सूत्रे प्रादयः इति पदस्य अनुवृत्तिः क्रियते, तदनन्तरं क्रियायोगे प्रादयः निपातसंज्ञकाः उपसर्गसंज्ञकाश्च भवन्ति इति अर्थः क्रियते। अत्रैव यदि वयम् एकमेव योगं कुर्मः तदा प्रादयः उपसर्गाः क्रियायोगे इति एकः योगः भवति चेत् तत्र लाघवमस्ति, किञ्च अभीष्टस्य अर्थस्य प्राप्तिः भविष्यति। अर्थात् क्रियायोगे प्रादयः निपातसंज्ञकाः भवन्ति इति अर्थस्यापि प्राप्तिः भविष्यति। तर्हि पुनः पृथक् योगकरणं किमर्थम् इति जिज्ञासा। तत्र शेखरकारः नागेशभट्टः वदति, प्रादीनां प्रादयः इति पृथक् संज्ञाकरणं प्रादीनां क्रियायोगाभावेऽपि निपातत्वाय। अर्थात् उपसर्गाः क्रियायोगे इत्यनेन सूत्रेण प्रादीनां तदा एव निपातसंज्ञा भवति यदा ते क्रियया सह युक्ताः भवन्ति, परन्तु अस्माकं क्रियायोगाभावेऽपि प्रादीनां निपातसंज्ञा अभीष्टा अस्ति, तदर्थं प्रादयः इति पृथक् योगः अपेक्षितः अस्ति। अन्यथा एकम् उदाहरणं वर्तते प्रगतः आचार्यः प्राचार्यः इति। अत्र किं भवति, तत्पुरुषसमासः अस्ति, अतः तत्पुरुषे तुल्यार्थ तृतीया सप्तम्युपमानाव्यय द्वितीया कृत्याः इत्यनेन सूत्रेण पूर्वपदस्य प्र इत्यस्य प्रकृतिस्वरः भवति। अत्र समासे प्र इत्यस्य गतः इति क्रियया सह योगः नास्ति, अत्र केवलम् आचार्येण सह योगः अस्ति। अतः क्रियायोगाभावात् अत्र प्र इत्यस्य प्रादयः इति सूत्रेण गतिसंज्ञा प्रादयः इति सूत्रेण निपातसंज्ञा भवति। यदि प्रादयः इति पृथक् योगः न स्यात् तर्हि अत्र अस्य निपातसंज्ञा न स्यात्। निपातसंज्ञाभावात् अव्ययसंज्ञा न भवति। अव्ययसंज्ञा न भवति चेत् तत्पुरुषे तुल्यार्थ तृतीया सप्तम्युपमान द्वितीया कृत्याः इत्यस्मिन् सूत्रे पठितं यद् अव्यय इति पदमस्ति तेन अस्य ग्रहणं न भविष्यति। ग्रहणं न भवति चेत् अत्र पूर्वपदस्य प्रकृतिस्वरः अर्थात् उदात्तस्वरः न सिद्ध्यति, प्र इत्यस्य उदात्तस्वरः न स्यात्। एतदर्थमेव नाम एतादृशः दोषः भवति। अयं दोषः यथा न स्यात् तदर्थं प्रादयः इति पृथक् योगः अपेक्षितः एव अस्ति इत्युक्त्वा अत्रैव विरम्यते। नमः सर्वेभ्यः।